रविवार को हमारे साथ स्टूडियो में होंगे विशेषज्ञ जो बात करेंगे इम्यूनिटी एंड हेल्थ के बारे में, बताएंगे कि स्वास्थ्य के लिए रोग प्रतिरोधक क्षमता का महत्व क्या है और अपनी रोग प्रतिरोधक क्षमता को कैसे बढ़ाया जा सकता है। इस विषय से जुड़े सवाल आप पूछ सकते हैं हमारे टोल फ्री नंबर 1800111234 पर। साथ ही आप अपने प्रश्न कार्यक्रम के दौरान ईमेल कर सकते हैं ddnewstotalhealth@gmail.com पर। तो देखिए रविवार 13 दिसंबर सुबह 8:30 बजे टोटल हेल्थ डीडी न्यूज और डीडी इंडिया पर। नमस्ते लैंड, मरहबन इलल हिंद, सलाम इंडिया, नमस्ते इंडिया, नमस्कार भारत। प्रधानमन्त्रिणा नरेन्द्र मोदिना पेरिस सहमत्यस्य 5 वर्षपूर्त्यवसरे आयोजितं ऋतुदशा महत्वाकांक्षोपवेशनं सम्बोधितं। तेनोक्तं यत् भारतं पेरिस सहमत्य लक्ष्यान् प्रति जागरूकं वर्तते, एवं च भारतं तल्लक्ष्यान् प्रति आशापरक योगदानत्वेन सहभागित्वं निभालयति। नूतन कृषि विधेयकानि अभिलक्ष्य हरियाणायाः 40 कृषकाणां प्रतिनिधिमण्डलमेकं गतदिवसे केन्द्रीय कृषि मन्त्रिणा नरेन्द्र सिंह तोमरेण सह नवदिल्ल्यां परिचर्चितवत्। जम्मू कश्मीरे जनपद विकास परिषदः कृते 6 चरणात्मकं मतदानकृत्यम् अद्य भविष्यति। चरणेऽस्मिन् जम्वां 17 कश्मीरोत्पत्यकायां च 14 निर्वाचनक्षेत्रेषु मतदातृभिः स्व मताधिकार प्रयोगो विधास्यते। कोरोना संक्रमणं विरुध्य प्रवर्तिते युद्धे भारतेन निरन्तरं प्राप्यते सफलता। अनारतं 5 दिवसेभ्यः नूतन संक्रमण संख्याः 63 न्यूना सञ्जाता। अमेरिकायाः औषध निर्मात्री समवायेन फाइजरेण कोविड-19 संक्रमणोन्मूलनाय विनिर्मितस्य सूच्यौषधस्य वितरणम् अद्य प्रभृति सञ्जायते। श्वः प्रथमं सूच्यौषधं प्रदास्यते। अभिवादे, अहमस्मि सुरेश चंद्र शर्मा। अत्र भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः विस्तरेण। पेरिस सहमत्यस्य 5 वर्षपूर्त्यवसरे आयोजितं ऋतुदशा महत्वाकांक्षोपवेशनं प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना सम्बोधितम्। अस्मिन् अवसरे प्रधानमन्त्रिणा मोदिना भणितं यत् भारतं पेरिस सहमत्य लक्ष्यान् प्रति जागरूकं वर्तते, एवं च भारतं तल्लक्ष्यान् प्रति आशापरक योगदानत्वेन सहभागित्वं निभालयति। I must humbly share with you that India is not only on track to achieve its Paris Agreement targets, but to exceed them beyond expectations. We have reduced our emission intensity by 21% over 2005 levels. Our solar capacity has grown from 2.63 gigawatts in 2014 to 36 gigawatts in 2020. Our renewable energy capacity is the 4th largest in the world. It will reach 175 gigawatts before 2022, and we have an even more ambitious target now, 450 gigawatts of renewable energy capacity by 2030. एवं च प्रधानमन्त्रिणा श्री मोदिना प्रतिपादितं यत् भारतेन वैश्विक स्तरीय अन्ताराष्ट्रिय सौर क्षेत्रीयस्य आपदारोधी संरचनायाश्च कृते समुद्घोषणा कृता वर्तते। On the world stage, India has pioneered
two major initiatives, the International Solar Alliance and the Coalition for Disaster Resilient Infrastructure. Excellencies, in 2047, India will celebrate 100 years as a modern, independent nation. To all my fellow residents of this planet, I make a solemn pledge today. Centennial India will not only meet its own targets, but will also exceed your expectations. नूतन कृषि विधेयकानि अभिलक्ष्य हरियाणायाः 40 कृषकाणां प्रतिनिधिमण्डलमेकं गतदिवसे केन्द्रीय कृषि मन्त्रिणा नरेन्द्र सिंह तोमरेण सह नवदिल्ल्यां परिचर्चितवत्। एतैः कृषकैः सम्भाषणावसरे प्रतिपादितं यत् एतानि विधेयकानि कृषकाणां हिताय वर्तन्ते, अपि च एतद्द्वारा ते मध्यस्थानां जालेन विमुक्ताः भविष्यन्ति। अतः एतानि विधेयकानि न कथमपि परावर्तनीयानि। आज हरियाणा के बहुत सारे किसान यूनियन के नेतागण और प्रगतिशील किसान मुझे मिलने के लिए आए। उन्होंने एक ज्ञापन देकर अपने हस्ताक्षर युक्त जो नए कानून आए उनका समर्थन किया और उन्होंने अपने अनुभव बताए कि किस प्रकार से नए कानूनों का फायदा किसानों को मिल रहा है और मिलना प्रारंभ हो गया है और वो इन कानूनों का समर्थन करते हैं। मैं इस अवसर पर उन सभी किसान बंधुओं का हृदय से कृषि मंत्रालय की ओर से बहुत बहुत स्वागत करता हूं, अभिनंदन करता हूं। कृषकाणाम् अनुसारी एतैः विधेयकैः ते लाभान्विताः भवन्ति। अतः अत्र कीदृग्विधस्य अपि संशोधनस्य नास्ति काचिदावश्यकता। केन्द्रेण कृषकाः नूतन कृषि संबद्ध आशंकानां निवारणाय समाश्वासिताः। कृषि मन्त्रिणा नरेन्द्र सिंह तोमरेण कृषकाः अध्यर्थिताः यत् ते पुनः सम्भाषणाय सम्भाषणीय पटले आमन्त्रिताः सन्ति। युगपदेव अमुना विघटकतत्त्वेभ्यः कृषक मञ्चस्य प्रयोगं न स्यात्, तदर्थमपि कृषकाः अग्रर्थिताः सन्ति। केन्द्रीय वाणिज्य मन्त्रिणा पीयूष गोयलेन स्पष्टीकृतं यत् अस्माभिः स्वीयः प्रस्तावः समक्षम् उपस्थापितमस्ति। सम्प्रति प्रदर्शनकारिणः निजयाचनाभिः साकं पुरस्सरन्तु। एकवारं पुनः प्रशासनेन कृषकाः अध्यर्थिताः यत् आन्दोलन मार्गं त्यक्त्वा मन्त्रिणा मार्गं स्वीकुर्युः। I can assure you these laws are for the benefit of nearly 100 million farmers across the country. This is one government which has been committed to farmer welfare. This is a government which has almost doubled procurement under minimum support price MSP, which is wrongly sought to be portrayed as being under danger. This is a government that has ensured that farmers get a 50% over their cost of production. प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना शनिवासरे दृश्य श्रव्य परान्तर्जालीय माध्यमेन 93तमं वार्षिक सम्मेलनं सम्बोधितं। वार्षिक सम्मेलनमिदं शुक्रवासरे प्रारब्धं जातम्। प्रधानमन्त्री वाणिज्योद्योग महासंघस्य वार्षिक सम्मेलनस्य वर्चुअल एक्सपो इति आन्तर्जालिकं प्रदर्शनमपि समुद्घाटितवान्। महासंघस्य वार्षिक सम्मेलनं दिसम्बर 11, 12, 14 तिथिषु समनुष्ठीयते। अस्य वार्षिक सम्मेलनस्य विषयोऽस्ति प्रेरितं भारतम् इति। सम्मेलनेऽस्मिन् विभिन्न मन्त्रिणः, अधिकारिणः, उद्योग जगतः, राजनयिकाः, अन्ताराष्ट्रिय विशेषज्ञाश्च सहभागित्वं निभालयन्ति। प्रधानमन्त्रिणा स्वीय सम्बोधने भणितं यत् फरवरी मार्च मासे स्थितिः अनिश्चिता आसीत्, परं सम्प्रति आर्थिकी स्थितिः समुत्साहिता वर्तते। तेन भणितं यत् कृषिक्षेत्रेषु निवेशमार्गाः समुत्पाटिताः सन्ति। महाराष्ट्रे बुलढाणा जनपदे चिखाल्यां शनिवासरे नूतनस्य कृषि विधेयकस्य समर्थने कृषक संघटनैः कृषकेभ्यः जागरूकता जनसभायाः आयोजनं कृतम्। विधेयकमिदं कृषकहिताय कल्पितमस्ति इत्यस्य बोधनम् अस्याः जनसभायाः उद्देश्यमासीत्। इयञ्च जनसभा कृषकाणां नेतुः शरद जोशिनः पुण्यतिथौ समायोजिता आसीत्।
जम्मूकश्मीरे जनपद विकास परिषदः कृते षष्ठचरणात्मकं मतदानकृत्यम् अद्य सम्पत्स्यते। राज्यस्य निर्वाचनायुक्तः के शर्मा व्यज्ञापयत् यत् चरणेऽस्मिन् एकाधिक343,40,700,000 मतदातारः 45,200 प्रत्याशिनां राजनीतिक भाग्यनिर्णयं विधास्यन्ति। अत्र चरणे जम्वां 17 कश्मीरोत्पत्यकायां च 14 निर्वाचनक्षेत्रेषु मतदातृभिः स्व मताधिकार प्रयोगो विधास्यते। मतदानार्थं कश्मीर संभागे 8,200,000, जम्वां च 63,800 मतदान केन्द्राणि स्थापितानि संजातानि। विदेशमन्त्रिणा एस जयशंकरेण निगदितं यत् वास्तविक नियन्त्रणरेखायाम् आपीडार्थं चीनदेश एव सम्पूर्णत्वेन उत्तरदायी वर्तते। तेन भणितं यत् चीनपक्षतः वास्तविक नियन्त्रणरेखायां सैन्यप्रेषणानुबन्धस्य उल्लङ्घनं वारं जातम्। विदेशमन्त्रिणा एतदपि प्रतिपादितं यत् ईदृक् कार्यानुबन्धेन चीनदेशं प्रति भारतीयजनभावनाः गाम्भीर्येण प्रभाविताः सञ्जाताः। चीनदेशेन स्थितौ एकपक्षीय परिवर्तनस्य प्रयासः विहितः। What has happened is not actually in the interest of China, because what it has done is it has significantly impacted public sentiment. I have seen the evolution. Professionally, I've seen the evolution of how the Indian public feels about China over the last many decades. The real danger is that the goodwill which was so carefully developed will dissipate. But I also would say that yes, we are being tested. I have every confidence that we will rise to the occasion. We will meet that national security challenge. But beyond that, at this time, I would really, frankly, keep my own counsel. कोरोना संक्रमणं विरुध्य प्रवर्तिते युद्धे भारतेन निरन्तरं प्राप्यते सफलता। अनारतं 5 दिवसेभ्यः नूतन संक्रमण संख्याः 63,000तोपि न्यूना सञ्जाता। पुणे नगरस्य विकसितस्य दैशिकं RNA इत्याख्यस्य सूच्यौषधस्य मानव परीक्षणमपि समनुमतम्। अमेरिकायाः औषधनिर्मात्री समवायेन फाइजरेण कोविड-19 संक्रमणोन्मूलनाय विनिर्मितस्य सूच्यौषधस्य वितरणम् अद्य प्रभृति संजायते। श्वः प्रथमं सूच्यौषधं प्रदास्यते। अमेरिकादेशीयः समवायः फाइजरः जर्मनीदेशीयः तत्सहयोगी बायोएनटेकश्च सोमवासरं यावत् अमेरिकायाः 45,100 स्थानेषु सूच्यौषधापूर्तिं विधास्यतः। ला लीगा इति प्रतिस्पर्धायां वर्तमान विजेतृणा रियल मैड्रिडेन शनिवासरे एटलेटिको मैड्रिडं विरुध्य स्पर्धा 2-0 विजिता। रियल पक्षतः कैसेमिरो क्रीडकेन स्पर्धायाः 15 निमेषे गोलाङ्कः अधिगतः। तदनन्तरं च तदीयं दलं 1-0 अग्रे सारितः। एवं च स्पर्धायाः द्वितीये चरणे एटलेटिको दलस्य ओब्लाकस्य स्वीये पक्षे एव गोलाङ्कमाध्यमेन रियल दलं 2-0 स्पर्धायां विजितं सञ्जातम्। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्। मम्मी की छुटकी, डैडी की गुड़िया, पल में जो भर दे खुशियों से दुनिया। खट्टी मीठी बातें, मस्ती मुलाकातें, दिल में बसी सबके इस घर की बेटियां। हर घर के हर दिल में बसा अमूल ताजा, हमेशा फ्रेश। इस घर की बेटियां।